हरिः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। ॐ नमो भगवते वेदपुरुषाय नमः। ॐ नमः श्री गुरुचरणकमलेभ्यो नमः। ॐ नमः श्री भगवते रामकृष्णाय नमः। ॐ नमः श्री भगवत्यै मातृदेव्यै नमः। ॐ नमः श्री भगवते यतिराजाय नमः। ॐ गणनाथ सरस्वती रविशुक्रबृहस्पतीन् पञ्चैतान् संस्मरन् नित्यं वेदवाणीं प्रवर्तयेत्। अथ ऋग्वेदीयं संज्ञानसूक्तम्। अस्य सूक्तस्य संवनन ऋषिः अनुष्टुप् छन्दः। संज्ञानं देवता श्रीरामकृष्णप्रीत्यर्थे ब्रह्मयज्ञजपे च विनियोगः। हरिः ॐ संसमिद्युवशे वृषन्नग्ने विश्वान्यर्य आम् इढस्पदे समिध्यसे सा नो वासून्यां भर संगाच्छध्वं संवदध्वं संवो मनांसि जानतां देवा भागयथा पूर्वे संजानानाम् उपासते समानो मन्त्रसमिति समानि समानं मनसः चित्तमेषां समानं मन्त्रमभिमान्त्र एव समानि नमो हविषा जुहोमि समानीव आकूति समानां हृदयानि वः समानमस्तु वो मनो यथा वस्सु सहासते। हरिः ॐ अथ ऋग्वेदीयं देवी सूक्तम्। अस्य सूक्तस्य भागां ऋषिः त्रष्टुप् छन्दः। सच्चित् सुखात्मकः सर्वगतः परमात्मा देवता श्री श्री शारदा देवी प्रीत्यर्थे ब्रह्मयज्ञजपे च विनियोगः। हरिः ॐ अहं रुद्रेभिर्वशुभिश्चराम्यहमादित्यैरुता विश्वदेवैः अहं मित्रावरुणो भा बिभर्म्यहमेन्द्राग्निम् अहमश्विनो भा अहं सोममाहनसं बिभर्म्यहं त्वष्टारमुतः पूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राप्ये
यजमानाय सुन्वते अहं राष्ट्रे सङ्गमानि वसूनां चिकितुषे प्रथमा यज्ञानां तामा देवा यदधुः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्ति मायासो अन्नमत्तियो विपश्यति अप्रारितिजये शृणोत्युक्तम् अमन्तभूमान्त उपक्षियन्ति श्रुतिश्रुतश्रद्धिवन्ते वदामि अहमेव स्वयमिदं वदामि जुष्टम् देवेभिरुतमानुषेभिः यं कामये तन्तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषेशरवे हन्तवाओ अहं जनाय समदं कृणोम्यहं द्यावा पृथिव्या विवेश अहं सुवे पितरमस्य मूर्धन् मम योनिरप्स्वान्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वो रामोऽन्यां वर्ष्मणोपस्पृशामि अहमेव वातैव प्रवाम्यां रभमानां भुवनानि विश्वा परो दिवापरहेण पृथिव्यै तावती महिना सम्बभूव हरिः ओम्। अथ ऋग्वेदीयं नासदीयसूक्तम् अस्य सूक्तस्य संवनन ऋषिः त्रष्टुप्छन्दः परमात्मा देवता स्वामी विवेकानंद प्रीत्यर्थे ब्रह्मयज्ञजपे च विनियोगः। हरिः ओम्। नासदासीन्नो सदासीत्तदानीं नासीद्रजो नो व्योमा परो यता किमावरेव कुहकस्य सर्वन्नं भक्तिमासीत् गहनं गभीरं न मृत्युरासीदमृतन्न तर्हि न रात्र्याम् अन्न आसीत् प्रकेतः आनीरवातं स्वधया तदेकम् तस्माद्धान्यन्न परः किञ्चनासा तम आसीत् तमसा गूढमग्रे प्रकेतं सलिलं सर्वमा इदं तुच्छेन भविहितैयदासीत् तपसस्तन्महिना जायतैकम् कामस्तदग्रे समवर्तताधिमनसो रेतः प्रथमै यदासीत सतो बन्धुमसति निरविन्दन हृदि प्रतीक्ष्या कवयो मनीषा तिरश्चिनो विततो रश्मिरेषा मधस्विदासी दुपरिस्विदासीता रेतोधा आसन् महिमान आसन् स्वधा अवस्थात् प्रयति परस्तात् को अद्धा वेदक इह प्रवोचत् कुत आजाता कुत इयं विश्रोष्टिः
अर्वाग्देवा अस्य विसर्जनेनाथा को वेदयत आवभूव यं विश्रोषिर्यत आवभूव यदि वा ददे यदि वा न यो अस्याध्यक्षः परमे व्योमंसो अंगवेद यदि वा न वेद हरिः ओम्। अथ ऋग्वेदीयं श्रद्धासूक्तम् अस्य सूक्तस्य श्रद्धाकामायनि ऋषिः अनुष्टुप्-छन्दः श्रद्धा देवता श्रीरामकृष्णप्रीत्यर्थे ब्रह्मयज्ञजपे च विनियोगः। हरिः ओम्। श्रद्धयाग्निः समिध्यते श्रद्धया हूयते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि प्रियं श्रद्धे तदतः प्रियं श्रद्धे विरासतः प्रियं भोजे सुयच्वस्वितं म उदितं कृधि यथा देवा असुरेषु श्रद्धा मुग्रेषु चक्रिणे एवं भोजेषु यच्वस्वस्माकम् उदितं कृधि श्रद्धां देवा यजमाना वायुगोपा उपासते श्रद्धां हृदयाया ऊत्या श्रद्धया विन्दते वसो श्रद्धां प्रातर्हवामहे श्रद्धां मध्यन्दिनं परि श्रद्धां सूर्यस्य निमृचि श्रद्धे श्रद्धापयेहनः। हरिः ओम्। ॐ आप्यायन्तु ममाङ्गानि वाक् प्राणचक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरो न निराकरणमस्त्व निराकरणं मेस्तु तदात्मनि निरते य उपनिषत्सु धर्मात् ते मयि सन्तो ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु।